आप देख रहे हैं डीडी कशिर, एहसास कश्मीर का। श्रद्धावान लभते ज्ञानम तत्परः संयतेन्द्रियः। ज्ञानम लब्ध्वा पराम शांति मचिरेणाधिगच्छति। ज्ञानार्जनाय सततं श्रद्धावन्तः अयि वार्तावली वीक्षकाः। इयम् अहं लता अभिनवे विशिष्टे च एतस्मिन् अंके भवतां समेषां सादरं स्वागतं समभिवन्दनं च समाचरामि। विद्याभ्यासेन शान्तिमधिगच्छन्तः प्रियाः समीक्षकाः, अहम् एषः नीतीश भारद्वाजः अपि बद्धाञ्जलिं नमामि भवतः सर्वान् दर्शकगणान्। दर्शकाः, भारतीय ज्ञान परंपरा समन्विते साहित्ये अनेकविधानि जीवनोपयोगीनि सुभाषितानि अनेकत्र सन्ति वर्णितानि। एतेषामेव शिक्षाप्रदानां सुभाषितानां संग्राहकः प्रसारकः च अस्ति अस्माकं वार्तावली कार्यक्रमस्य प्रथमः भागः। आयान्तु तावत् कार्यक्रमस्य समारम्भं कुर्मः, सुभाषितं च प्रस्तुमः। सम्यगालोचना सत्या वासना प्रविलीयते, वासना विलये चेतः शममायाति दीपवत्। भली भांति विचार करने से और सत्य के अभ्यास से वासनाओं का विनाश हो जाता है तथा वासनाओं के नाश से चित्त उसी प्रकार शांत हो जाता है जैसे तेल के समाप्त हो जाने पर दीपक बुझ जाया करता है। Contemplating properly through the practice of truth, desires are destroyed. And with the destruction of desires, the mind becomes tranquil, just like a lamp extinguishing when the oil is exhausted. सत्याभ्यासेन विचार्य कर्म करणं शिक्षयति सुभाषितम्। नीतीश, ननु कर्मद्योतकः एव अस्ति अस्मदीयः अग्रिमः प्रवाही वार्ता प्रभागः अपि। समुचितम्। दर्शकाः, विचार्य कृतानां कर्मणां सम्पूर्णेऽपि जगति कथं प्रभावः दृश्यमानः अस्ति इति जानीमः अत्र प्रसार्यमाणेन प्रवाही वार्ता माध्यमेन। पूर्वोत्तर यात्रायां गतः प्रधानमन्त्री नरेन्द्र मोदी अरुणाचल प्रदेशस्य राजधान्यां ईटानगरे विकसितं भारतं विकसितं उत्तरपूर्वम् इति कार्यक्रमे सहभागितां समाचर्य सेलासुरङ्गोद्घाटनं समेत्य 55 सहस्रकोटि मुद्रायाः विकासपरियोजनानां शिलान्यासम् उद्घाटनं च कृतवान्। असम राज्यस्य यात्रायां गतः प्रधानमन्त्री नरेन्द्र मोदी काजीरंगा इति राष्ट्रियोद्यानम् अवलोक्य उद्यानस्य कर्मिणः मिलितवान्। प्रधानमन्त्रिणः मोदिनः यूनेस्को इति संयुक्त राष्ट्र शैक्षिक वैज्ञानिक सांस्कृतिक संघटनेन घोषितस्य विश्व रिक्तस्थलस्य एषा प्रथमा यात्रा अस्ति। प्रधानमन्त्री नरेन्द्र मोदी असम राज्यस्य जोरहाट स्थले विश्व प्रसिद्धस्य अहोम जनरल लाचित बरफुकन वर्यस्य सपादैकशत फीट परिमितायाः स्टेच्यू ऑफ वेलोड इति नाम्ना प्रसिद्धायाः उत्तुंग कांस्य प्रतिमायाः अनावरणं कृतवान्। प्रतिमा प्रतिष्ठितं प्राङ्गणम् एतत् लाचित बरफुकन सांस्कृतिक केन्द्रत्वेन विकसितमस्ति, यत्र संग्रहालयद्वयमपि निर्मितमस्ति। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ली स्थिते भारत मण्डपम् इत्यत्र प्रथमतः 20 श्रेण्याः अन्तर्गतं 23 विजेतृभ्यः राष्ट्रिय रचनाकार पुरस्कारान् प्रदत्तवान्। अत्र अवसरे प्रधानमन्त्री उपस्थितं जनसमूहं सम्बोधयन् प्रतिपादितवान् यत् भारतेन सम्बद्धाः कथाः, रिक्थगतः इतिहासः, परम्परा च जगता समं संविभाजयितुं शक्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी जम्मू कश्मीरस्य श्रीनगरस्थे बक्षीति क्रीडाङ्गणे विकसित भारत विकसित जम्मू कश्मीर इति कार्यक्रमे सम्मिलितः अभवत्। जम्मू कश्मीरे कृष्यर्थव्यवस्थां प्रोत्साहयितुं प्रायः 5 सहस्रकोटि मुद्रा परिमितं समग्र कृषि विकास कार्यक्रमं राष्ट्राय समर्पितवान्। सममेव प्रधानमन्त्री नरेन्द्र मोदी भारते पर्यटन प्रोत्साहनम् उद्दिश्य चलो इंडिया वैश्विक प्रवासीत्यभियानस्यापि शुभारम्भं कृतवान्। लक्षद्वीप समूहस्य मिनिकोय इत्येतस्मिन् समुद्रमार्गे नौसेनायाः शक्ति संवर्धनार्थं INS जटायु इत्येतत् सेवाक्षेत्रे सिद्धं जातम्। तावत् कोच्चिस्थले INS गरुड इत्यत्र स्क्वाड्रन् इत्यत्वेन समावेशितं गतं MH-60R सीहॉक मल्टी रोल हेलिकॉप्टर इति विशिष्टम् उदग्रयानम्।
राष्ट्रपति पदासीनायाः द्रौपदी मुर्मू वर्यायाः अथ केन्द्रीय शिक्षा मन्त्रिणः विश्वविद्यालयस्य कुलाधिपतेः च धर्मेन्द्र प्रधानस्य उपस्थितौ नवदिल्ली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमः दीक्षान्त समारोहः सुसम्पन्नः। अत्रान्तरे छात्रेभ्यः पाठ्यक्रमोपाधयः अथ 5 संस्कृत विद्वद्भ्यः डीलिट् इति मानदोपाधयः प्रदत्तं गताः। सममेव विद्यायुर्वेदादि 5 पाठ्यक्रमाणां लोकार्पणमपि शिक्षामन्त्री अकरोत्। वीक्षकाः प्रवाहि वार्ताः तु सुस्पष्टं परिभावयन्ति यत् विचारिताः घटनाक्रमाः कथं भवन्ति विकासद्योतकाः इति। सर्वथा सत्यम्। अतः सम्पूर्णे अपि संसारे संस्कृतस्य सम्प्रसार प्रभावमपि सतथ्यं हि द्योतयन्ति एताः प्रवाहि वार्ताः। तथ्यास्पदं ब्रवीति नीतीश। वीक्षकाः यथा कस्यापि ज्ञानस्य सम्प्रसारणाय शिक्षा भवति महती आवश्यकी, तथैव संस्कृतस्य अथ संस्कृत साहित्ये वर्णितस्य ज्ञानस्य अपि प्रसाराय संस्कृतस्य अध्ययनमस्ति अतीव आवश्यकम्। अतः एव न केवलं देशे प्रत्युत विदेशेषु अपि संस्कृतस्य समुन्नत्यर्थं संस्कृतस्य अध्ययनाध्यापनं समाचर्यमाणमस्ति। आयान्तु तावत् कार्यक्रमस्य अग्रिमे प्रभागे सद्यः एव अनुष्ठितं केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथम दीक्षान्त समारोहम् उद्दिश्य संस्कृताय समर्पितानां छात्राणाम् अथ विदुषाम् उपलब्धि विषयकं वृत्तमिह अवलोकयन्तु। स्वरूप संपन्नतादृशा भारतस्य संस्कृत विश्वविद्यालयेषु बृहत्तमः विश्वविद्यालयः अस्ति नवदिल्ली स्थितः केन्द्रीय संस्कृत विश्वविद्यालयः। एतस्य 12 परिसरयुतस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमः दीक्षान्त समारोहः दिल्ली स्थितस्य यशोभूमि इत्यस्याः हृदयकमल सभागृहे सुसम्पन्नः। दीक्षान्त समारोहे राष्ट्रपति पदासीना द्रौपदी मुर्मु अथ च केन्द्रीय शिक्षा मंत्री विश्वविद्यालयस्य च कुलाधिपतिः धर्मेन्द्र प्रधानः अपि उपस्थितौ आस्ताम्। कार्यक्रमे राष्ट्रपतिवर्या वैदिक ऋषिकाणाम् उल्लेखं कुर्वती महिलानाम् अधिकाधिकं शिक्षाम् आलक्ष्य साग्रहं प्रतिपादितवती। आज उपाधि प्राप्त करने वाले विद्यार्थियों में लगभग 47% संख्या छात्राओं की है। ये महिला सशक्तिकरण के प्रयासों में इस केंद्रीय संस्कृत विश्वविद्यालय का सराहनीय योगदान है। केन्द्रीय शिक्षा मंत्री अथ विश्वविद्यालयस्य कुलाधिपतिः धर्मेन्द्र प्रधानः एतं केन्द्रीय संस्कृत विश्वविद्यालयं प्रशंसन् उक्तवान् यत् विभिन्न राज्यस्थितेषु केन्द्रीय संस्कृत विश्वविद्यालय परिसरेषु संस्कृत शास्त्राणाम् अध्ययनम् अध्यापनम् अनुसन्धानकार्यं च उत्तमतया जायमानम् अस्ति। सेंट्रल संस्कृत यूनिवर्सिटी ने यह अभिनव कदम उठाया है जहां संस्कृत और आयुर्वेद के बीच की खाई को पूरा किया जाएगा। राष्ट्रपति वर्यायाः भाषणेन सर्वेपि प्रेरिताः ऊर्जान्विताः च जाताः। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथम दीक्षान्त समारोहे सम्मान्याः राष्ट्रपति महोदयाः छात्रान् अभिनन्दयामासुः। विशेषतः विश्वविद्यालयस्य कुलगीतं स्वीकृत्य ततः कथं छात्राः परम्पराम् आधुनिक विद्याश्च योजयन्तु इति ते बोधितवन्तः। तद् अद्भुतम् अपूर्वञ्च आसीत्। छात्राः अत्यन्तं प्रेरिताः। एतस्मिन् एव कार्यक्रमे 5 संस्कृत विद्वद्भ्यः डिलिट् इति मानदोपाधयः अपि प्रदत्ताः। अनेन व्याहारेण नितरां संस्कृत विद्यार्थिनः सन्तुष्टा भवेयुः तथा च अत्यन्तम् उत्तेजनं च भविता। जो उपाधि मिली है उस उपाधि से मैं ही कृतकृत नहीं हुआ हूँ, वरन संस्कृत भाषा संस्कृत जगत उससे कृतकृत हुआ है। भारतस्य एकं संक्षिप्तं रूपम् अत्र दृश्यते। संपूर्णं भारतम् अत्र आगतमस्ति। महान् सन्तोषः, महान् अनुग्रहः। अथ च छात्रेभ्यः पाठ्यक्रमोपाधयः अपि प्रदत्तं गताः। तत्रैव आयुर्वेद भारतीय ज्ञान परम्परादि 5 पाठ्यक्रमाणां लोकार्पणमपि शिक्षा मंत्री धर्मेन्द्र प्रधानः अकरोत्। कार्यक्रमे प्रायः 10 संस्कृत विश्वविद्यालयानां कुलपतयः, विभिन्न विश्वविद्यालयानां संस्कृत विभागस्य आचार्याः, अध्यक्षाः च सहभागं कृतवन्तः।
भारतवर्षस्य ये केपि विश्वविद्यालय सर्वत्रैव भारतीयज्ञान परम्पराया अध्यापनं भविष्यति तत्र केन्द्रीयसंस्कृतविश्वविद्यालयः सहयोगं करिष्यति। संस्कृत भारती संघटनस्य च अखिल भारतीयः संघटन मंत्री कार्यक्रमं भृशं प्रशंसितवान्। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथम दीक्षांत समारोहे भागं गृहीत्वा अहं तु अभिभूतः। अत्र संपूर्णस्य देशस्य विभिन्न भागेभ्यः ये छात्राः आगतवन्तः ते सर्वे प्रेरिताः संस्कृतं केवलम् एक संस्कृते उपाधि प्राप्तिः एव न विभिन्न सामाजिक क्षेत्रेषु वयं गत्वा तत्र साधनां कर्तुं शक्नुमः इति भावः जागृतः। संस्कृत क्षेत्रे अभूतपूर्व परिवर्तनम् इदानीं दृश्यते। समाजः संस्कृतम् इच्छति। एतस्मिन् कार्यक्रमे मुख्य अतिथिरूपेण राष्ट्रपतिपदासीना द्रौपदी मुर्मु वर्या अत्र उपस्थितवती अथ च छात्रेभ्यः सुवर्णपदकम् अपि प्रदत्तवती। एतस्मिन् कार्यक्रमे प्रायः सर्वेपि संस्कृतज्ञाः छात्राः आचार्याः सर्वेपि प्रसन्नचित्ताः सन्ति अथ च संस्कृताय भविष्ये किमपि कर्तुं सिद्धाः दृश्यन्ते। छायांकनकारेण राजेश शर्मणा सह अहं गवीश द्विवेदी, वार्तावलीवृत्तं डीडी न्यूज़। साधु केन्द्रीय संस्कृत विश्वविद्यालये नूनम् आयुर्वेद विद्यादि पाठ्यक्रमाणां लोकार्पणेन संस्कृत प्रेमिणां कृते किं वा संस्कृतेतर जनानां कृते विशेषः लाभः भवेत् दृष्टिङ्गतः। आम्, संस्कृताध्ययन दिशि लोकेषु अतोपि सहजता भविष्यति। साम्प्रतं दर्शकाः अधुना क्रमः अस्ति त्रिज्या प्रभागस्य। नितीश अद्य विशेष संवादाय साधित साक्षात्कारः कः अस्ति विशिष्टः जनः? प्रिय वीक्षकाः, जानन्ति एव भवन्तः यत् अचिरादेव संस्कृत लघु चलचित्र महोत्सवस्य भव्य आयोजनं जातमिति। तत्र अस्माकं सहयोगिना नारायण दत्त मिश्रेण एतस्य महोत्सवस्य आयोजिकायाः संस्थायाः संस्कृत भारत्याः अखिल भारतीय संचार प्रमुखेण शिरीष कुमार वर्येण सह आसीत् साधितः साक्षात्कारः। अधुना पश्यन्तु तमेव साक्षात्कार विशेषं यत्र जनसञ्चार पटलेषु संस्कृतस्य श्रीवृद्ध्यै उपायाः सन्ति चर्च्यमाणाः। प्रिय दर्शकाः, नमस्कारः। अद्य वयं स्मः चेन्नैनगरे, यत्र संस्कृत लघुचलचित्र महोत्सवस्य आयोजनम् अपि जातम्। वस्तुतः अहम् अद्य पार्श्वे अस्मि महोदयस्य श्रीरीशकुमारस्य, यः संस्कृत भारत्याम् अखिल भारतीय स्तरे कार्यं करोति, प्रचार प्रमुखः वर्तते असौ। तर्हि महोदय, वार्तावल्यां भवतः तु आदौ स्वागतमस्ति। मम प्रथमः प्रश्नः एषः यत् अखिल भारतीय स्तरे भवान् संस्कृतस्य नाम प्रचार प्रसारः इतोपि नाम द्विगुणितः अधिकः स्यात् एवं तत्र ध्यात्वा भवान् सर्वं कार्यं करोति, वस्तुतः सर्वं सम्पादयन् अस्ति। तर्हि अत्र किं परिवर्तनं जायमानमस्ति विगतेषु 40 वर्षेषु भवद्दृष्ट्यां? पूर्वं सामान्य व्यवहारे संस्कृतं न दृश्यते स्म। अधुना सामान्य व्यवहारे जनाः संस्कृतेन भाषन्ते, सम्भाषणं कुर्वन्ति। कदाचित् केचन जनाः संस्कृतमातृभाषिणः अपि सन्ति। येषां गृहे सर्वे संस्कृतेन एव भाषन्ते, तादृशानि गृहाणि अपि सन्ति। अतः संस्कृतं श्रोतुं श्रोतारः प्रेक्षकाः लब्धाः सन्ति। एवम् एतदेकं परिवर्तनम् अधुना दृश्यते। संस्कृतं श्रोतुं, संस्कृतव्याख्यानं श्रोतुं, संस्कृतचलचित्राणि द्रष्टुं जनाः आगच्छन्ति। एषः एकः उत्तमः परिवर्तनविषयः अस्ति।
अस्तु यथा भवता उक्तं चलच्चित्राणाम् अपि सन्दर्भः भवता स्मृतः तर्हि नाम अचिरादेव तत्र पञ्चमः तत् संस्कृतलघुचलच्चित्रमहोत्सवः आयोजितं गतः अस्ति तर्हि अत्र नाम कति चलच्चित्राणि आगतानि यदाधृत्य नाम संस्कृतज्ञाः अपि आत्मगौरवम् अनुभवेयुः यत् वस्तुतः संस्कृते नाममात्रं नाम चलच्चित्रं न भवति वस्तुतः बहूनि चलच्चित्राणि ईदृशेषु अवसरेषु निर्मीयमाणानि सन्ति इति सत्यं 5-6 वर्षात् प्राक् यदि भवता अनुभूतं स्यात् तर्हि एतादृशानि चलच्चित्राणि लघुचलच्चित्राणि न दृश्यन्ते स्म सत्यं परन्तु यूनां सहभागः अधुना सर्वेषां हस्ते ब्रह्मणभाषायन्त्रमस्ति तत्र नाम के विषयाः भवता दृष्टिं गताः यत् केवलं धर्मः आसीत् वा भक्तिः आसीत् वा राजनीतिः वयं तु एवं सूचितवन्तः यत् ये वर्तमानकालीनाः विषयाः भवन्तु एवं संस्कृतम् इत्युक्ते पुरातनं प्राचीनं तावदेव न संस्कृतं वर्तमानकाले अपि अस्ति सामान्यजनानां व्यवहारेषु अस्ति अधुना यदि वयं पश्यामः यूनां समस्याः तं विषयम् अधिकृत्य चलच्चित्राणि महाविद्यालयीन छात्राणां प्रश्नाः तेषाम् अनुभवाः तान् अधिकृत्य चलच्चित्राणि एतादृशानि बहूनि चलच्चित्राणि अधुना आगच्छन्तः सन्ति वयं तथैव सूचितवन्तः यत् विषयाः वर्तमानकालीनः भवेत् अतः विविधेषु विषयेषु संस्कृतेन युवकाः चलच्चित्राणि कुर्वन्ति तस्य शनैः अहं मन्ये एषः यदि प्रसारः इतोपि वर्धते तर्हि संस्कृतं प्रत्येकं जनस्य हस्ते वयं नयामः प्रसारस्य क्षेत्रं वस्तुतः इदानीं यद् वर्तते नाम सुविस्तृततरं तदस्ति नाम अन्तर्जालीयक्षेत्रं तर्हि यत्र नाम फेस्बुक् अस्ति सोशल मीडिया सोशल मीडिया इति सामान्यतः एकशब्देन यदि वदामः तर्हि सोशल मीडिया इत्यत्र संस्कृतज्ञाः येऽपि कार्यं कुर्वन्तः सन्ति तान् भवान् कथमिव तत्र विकासयति वयं संस्कृतभारती द्वारा एतेषु सर्वेषु सामान्यतः मुख्य ये प्लेटफॉर्म्स सन्ति सोशल मीडिया मध्ये फलकानि उदाहरणार्थं ट्विटर अधुना एक्स इति अस्ति अथवा फेसबुक इंस्टाग्राम कू अस्ति थ्रेड्स इति अस्ति अथवा एतेषु सर्वेषु तथैव टेलिग्राम मध्ये चैनल व्हाट्सएप चैनल एवं वयं संस्कृतभारती नाम्ना सर्वत्र सर्वेषु प्लेटफॉर्म मध्ये अस्माभिः निर्मितानि सन्ति तत्र युवकाः भिन्न विषयेषु पोस्ट लिखन्ति चित्राणि निर्मान्ति ग्राफिक्स कुर्वन्ति तेन आधारेण वयं प्रसारयामः ते प्रेषयन्ति युवकाः तत्र मुख्यतः संस्कृतविषये अस्माकम् एवं दृष्टिः अस्ति यत् संस्कृतविषये जनानां मनसि ये भ्रमाः सन्ति तेषां निराकरणं भवेत् उदाहरणार्थं संस्कृतं कठिनम् इति जनाः चिन्तयन्ति वयं सरलमानकसंस्कृतस्य उपयोगं कुर्मः तेन कारणेन सरलतया जनाः अवगच्छन्ति यदि वयं सरलतया संस्कृतेन वदामः जनाः अवगच्छन्ति अतः संस्कृतं सरलं द्वितीयं संस्कृतं केवलं धर्मविषये वा दर्शनविषये तत्त्वज्ञानविषये केवलं व्याकरणम् एवं संस्कृते नास्ति तर्हि संस्कृते सर्वे विषयाः भवितुम् अर्हन्ति वर्तमानकालीनाः विषयाः भवितुमर्हन्ति एतद्वयं दर्शयामः द्वितीयं यथा संस्कृतविषये भ्रमाः सन्ति तेषां निराकरणं तथैव संस्कृतस्य ज्ञानवैभवं संस्कृतं ज्ञानभाषा वर्तते अतः तस्याः यद् ज्ञानवैभवम् अस्ति तदपि जनानां पुरतः आगच्छति वयं साइंस इन संस्कृत इति विषयम् अधिकृत्य वर्षद्वयं वयं प्रति सप्ताहम् एकं पोस्ट वयं कृतवन्तः कौटिल्य अर्थशास्त्रम् इति विषयं स्वीकृत्य वयम् एकवर्षपर्यन्तं प्रतिसप्ताहं पोस्ट कृतवन्तः शोधात्मकं वस्तुतः भरतमुनिनाट्यशास्त्रिविषये तर्हि एवं जनाः जानीयुः यत् एतादृशाः ग्रन्थाः संस्कृते सन्ति एतेषाम् अध्ययनं वर्तमानकाले अपि उपयुक्तम् एतत् जनाः अनुभवेयुः
महोदयः वस्तुतः वयमपि प्रचारकर्मणि निरताः यथा भवन्तः नाम तत्र वीक्षन्ते एव तर्हि अहं ज्ञातुकामः यत् दूरदर्शनादिषु ये कार्यक्रमाः भवन्ति ते कथमिव भवद्दृष्ट्यां कथमिव तत्र संस्कृतस्य प्रचारकर्मणि स्वयोगदानं नाम तत्र अग्रे कुर्वन्ति योगदानं प्रयच्छन्ति। अहं मन्ये अस्माभिः बिन्दुद्वयं स्वीकृत्य एकं संस्कृतविषये भ्रमाणां निराकरणं तथैव संस्कृतस्य ज्ञानवैभवं जनानां पुरतः उपस्थापनीयं। भारतीय ज्ञानविज्ञानपरम्परा सर्वं संस्कृते एव सामान्यतः, अतः भारतीय ज्ञानविज्ञानपरम्परायाः अवगमनं सामान्यजनानां नास्ति। नैकेषु विषयेषु लक्षशः शतशः ग्रन्थाः सन्ति इति जनाः न जानन्ति, अतः तद् ज्ञानं जनानां भवेत्। एतदर्थं दूरदर्शनमाध्यमेन अपि इलेक्ट्रानिक् मीडिया मध्ये अपि एवं यदि भवति तर्हि महते लाभाय। संस्कृतं मनोरञ्जनस्य अपि भाषा अस्ति। नाटकानि उत्तमानि नाटकानि संस्कृतेन लिखितानि सन्ति खलु। किमर्थं लिखितानि? जनाः पश्यन्ति स्म, अतः एव ते लिखितवन्तः। अतः संस्कृतं पुरा मनोरञ्जनस्य भाषा आसीदेव, अतः वर्तमानकाले किमर्थं न भवितुमर्हति? यतः जनानां मनोरञ्जनस्य भाषा संस्कृतं भवेत्, तदर्थं तादृशानि चलच्चित्राणि तादृशानि नाटकानि यदि वयं इलेक्ट्रानिक् माध्यमद्वारा सर्वत्र प्रसारयामः तर्हि सामान्यजनानाम् आकर्षणं भवेत्। मम अन्तिमः प्रश्नः यत् नाम यूनां कृते भवतः कः सन्देशः स्यात् संस्कृतस्य श्रीवृद्ध्यै? अहं तु मन्ये यूनां पुरतः एतदेकम् आह्वानमस्ति यत् अस्माकं पूर्वजानाम् एतद् ज्ञानभण्डारं वयम् उद्घाटयामः, तद् जनानां पुरतः आनयामः। अनेन ज्ञानेन एव अस्माकं पूर्वजाः भारतं सुवर्णशालिनं राष्ट्रं कृतवन्तः, वैभवशालिनं राष्ट्रं कृतवन्तः। तद् ज्ञानम् अस्माभिः किमर्थं त्यक्तव्यं? तद् ज्ञानम् अस्माभिः स्वीकरणीयं। हाँ, अन्यभाषाभिः यद् ज्ञानम् अस्ति तदपि स्वीकुर्मः, परन्तु संस्कृते यद् ज्ञानम् अस्ति तद् ज्ञानभण्डारमपि वयं स्वीकृत्य अन्यभाषासु अपि अस्ति तदपि स्वीकुर्मः। द्वयोः संयोजनेन वर्तमानसमस्यानां निराकरणं कृत्वा भारतं पुनः विश्वे सर्वश्रेष्ठं राष्ट्रं वैभवशालिनं राष्ट्रं कुर्मः। एतादृशम् आह्वानं अधुना युवभिः स्वीकरणीयम् इति अहं मन्ये। जी सत्यं। दर्शकाः, एष महोदयः आसीत् श्रीरिषुकुमारः, यः नाम संस्कृतस्य प्रचारकर्मणि नाम किं किं संस्कृतभारती आचरति अथ अस्माभिः किं किं कर्तव्यम् एतत् सर्वं तावत् विशदितवान्। तावत् महोदय भवता अत्र नाम अस्मभ्यं समयः उपकल्पितः तदर्थं बहुशः धन्यवादाः नमामि। अहमपि पुनरपि धन्यवादाः। शोभनं मित्राणि, अस्माकं भारतीयाभिज्ञानं संस्कृतेन सम्भाषणेन संस्कृतेन पठनेन च भवति। आम्, उक्तमपि संस्कृतिः संस्कृताश्रिता इति। दर्शकाः, सुविशाले संस्कृतार्णवे सन्ति बहवः विषयाः, तत्र सङ्गीतविषयः तु विशिष्टः एव। अधुना च समयः समायातः कार्यक्रमस्य संस्कृत सङ्गीत निर्झरी प्रभागस्य। आगच्छन्तु दर्शयामः एतां संस्कृताधृतां सुमधुर प्रस्तुतिम्। नमः शिवाय च नमः
प्रियदर्शकाः यथा निश्चितकार्यक्रमस्य अर्धहोरावधिकः कालः अधुना समाप्तिमेति। आज्ञापयन्तु च अस्मान् पुनरागमनाय। अग्रिमे सप्ताहे नूतनाङ्केन सह नवविषयान् च समादाय पुनः उपस्थास्यामः वयम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थं वन्दे महाकाल महासुरेशम्। नमः शिवाय शिवतराय च।